ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। सर्वेभ्यो नमो नमः। मम नाम मीनकेतन महान्तो। मम अनुक्रमांक 98। मम एनरोलमेंट नंबर SS24250751। अहम केंद्रीय संस्कृत विश्वविद्यालय श्री रणवीर परिसरे शिक्षाशास्त्री विभागस्य प्रथम वर्षे पठामि। अस्माकं शिक्षाशास्त्री प्रथम वर्षे पञ्चपत्राणि सन्ति। तेषु पत्रेषु द्वितीयपत्र भवति अधिगम विकासयो मनोविज्ञानम्। एतस्य पत्रस्य चतुर्थ अनुमिति अन्तर्गतं बुद्धिः प्रकाराः सम्प्रतयः सिद्धान्ताः च विषये सम्प्रति अहं किञ्चित् उपस्थापना करोमि। बुद्धि नाम इंटेलिजेंस। इंटेलिजेंस शब्दः लैटिन भाषा इंटेलिजर इति शब्दात् आगतः, जस्य अर्थः भवति अवगन्तुम्। बुद्धिः एकः प्रमुख निर्माणः अस्ति, जो व्यक्तिः परस्परं कथं भिन्नः इति ज्ञातुं नियोजितं भवति। जनाः यस्मिन् वातावरणे निवसन्ति तदनुसारं स्वव्यवहारं कथम् अनुकूलयन्ति इति अपि अवगमनं भवति। बुद्धिः व्यक्तेः स्वस्य परिवेशस्य सामना कर्तुं क्षमता अस्ति। बुद्धिः व्यक्ति समग्र व्यवहारस्य लक्षणं भवति, तथा च तस्य क्षमतानां योगः भवति, ये परिमाणात्मकरूपेण भेदनीयाः सन्ति। बुद्धि परिभाषा। विनय महोदयस्य मतानुसारं बुद्धि सम्यक् न्यायं कर्तुं, सम्यक् तर्कं कर्तुं, सम्यक् कार्यं कर्तुं च क्षमता अस्ति। वेक्सलर महोदयस्य मतानुसारं बुद्धिः व्यक्तेः तर्कसङ्गतरूपेण चिन्तयितुम्, उद्देश्यपूर्णरूपेण कार्यं कर्तुं, स्वस्य वातावरणेन सह प्रभावीरूपेण व्यवहारं कर्तुं च वैशिकं या समुच्चय क्षमता अस्ति। वैज्ञानिक महोदयस्य मतानुसारं बुद्धिः अपेक्षाकृतं नवीनं परिवर्तनशीलं च परिस्थितिं शिक्षितुं, समायोजितुं च क्षमता अस्ति। स्टेनबर्ग महोदयस्य मतानुसारं बुद्धिः स्वस्य लक्ष्यं, स्वस्य समाजस्य संस्कृतेः च लक्ष्यं साधयितुं वातावरणम् अनुकूलनं, आकारं चयनं च कर्तुं क्षमता भवति। बुद्धेः प्रकृति। इयं सहजं मानसिक क्षमता अस्ति, या वर्धते पर्यावरणेन प्रभाविता च भवति। नूतनतानां परिवर्तितानां वा परिस्थितीनां शीघ्रं सम्यक् च अनुकूलतां दर्शयति। तर्कः, आलोचना, निर्णयः इत्यादिना उत्तरमानसिकक्रियायाः कर्तुं क्षमता अस्ति। सम्बन्धस्य अमूर्ततायाः च अवलोकनस्य सामर्थ्यं दर्शयति। कठिनकार्यसमस्यानां च शिक्षणस्य समाधानस्य च क्षमता अस्य अभिप्रायः अस्ति। बुद्धि प्रकाराः। बुद्धि त्रिधा विभज्यते, यथा मूर्त बुद्धिः, अमूर्त बुद्धिः, सामाजिक बुद्धिः। मूर्त बुद्धिः नाम कॉन्क्रीट इंटेलिजेंस। मूर्तः बुद्धिः व्यवहारिक बुद्धिः इत्यपि कथ्यते। मूर्त वस्तूनां विषये चिन्तनं तथा च आवश्यकता अनुरूपं तस्मिन् परिवर्तन सम्पादन अपि विधीयते। अमूर्त बुद्धिः नाम अब्स्ट्रैक्ट इंटेलिजेंस। एतस्य अन्य नाम सैद्धान्तिक बुद्धिः भवति। अमूर्तानां
तत्त्वानां चिन्तनस्य क्षमता इव अमूर्त बुद्धिः इति उच्यते। सामाजिक बुद्धिः नाम सोशल इंटेलिजेंस बुद्धि तृतीयः भेदः थंडाइक महोदयेन ईसाया 1920 तमे अब्दे विकसिता सामाजिक बुद्धि इति वर्तते। एतादृशी बुद्धि राजनैतिकेषु धार्मिकेषु सामाजिकेषु च नेतृत्वं स्फुटं परिलक्ष्यते। बुद्धेः सिद्धान्तः एकतत्व सिद्धांत यूनिफैक्टर थियोरी। बुद्धे एतस्य सिद्धान्तस्य प्रवर्तकेषु बिने टर्मन स्टोन महोदयस्य प्रमुखः विद्यन्ते। ते बुद्धिम् अखण्ड विभाज्य च मन्यते। सिद्धांत अयं एकतंत्र सिद्धान्तरूपेण प्रसिद्ध वर्तते। एतस्मिन् विषये हैजलिट महोदयस्य मतं वर्तते यत् बुद्धि एतादृशी योग्यता वर्तते जा जनस्य सर्वाणि मानसिककार्याणि प्रभावयति इति। द्वितत्व सिद्धांत टू फैक्टर थियोरी। ब्रिटेन देश वास्तव्येन चार्ल्स स्पियरमैन महोदयेन ईसाया 1904 तमे अब्दे स्वकीये शोधपत्रे बुद्धितत्व सिद्धान्तस्य प्रवर्तनं कृतम्। विविधैः प्रयोगैः तेन सुनिश्चितं यत् बुद्धिः सामान्यतत्त्वं जनरल फैक्टर नाम जी फैक्टर विशिष्ट तत्त्वं स्पेसिफिक फैक्टर नाम एस फैक्टर विद्यते। बहुतत्व सिद्धांत मल्टी फैक्टर थियोरी। सिद्धांत अस्य प्रवर्तकः थॉर्नडाइक महोदयः वर्तते। ख्रीष्टस्य 1926 तमब्दे स प्रचलितस्य बुद्धि द्वितत्व सिद्धान्तस्य खण्डनं विधाय बहुतत्व सिद्धान्तं प्रतिपादितवान्। तन्मते बुद्धि नैकस्तव्यै निर्मिता वर्तते। बुद्धि हि वस्तून् अनेकासां लघु योग्यतानां समुच्चय वर्तते। समूहतत्व सिद्धांत ग्रुप फैक्टर थियोरी। यानि तत्त्वानि मानसिकासु योग्यतासु तु नैव वर्तन्ते परं विविधासु क्रियासु सामाजिक समाविशन्ति तन्नैव समूहतत्त्वानि नाम्ना प्रसिद्धानि सन्ति। अस्य सिद्धान्तस्य प्रवर्तकेषु अमेरिकादेशस्य थर्स्टन महोदयस्य नाम विशिष्ट वर्तते। अस्तु, नमो नमः।